धनदा देवी स्तोत्रम् अतः सम्प्रवक्ष्यामि धनदा स्तोत्रम् उत्तमम् यदोक्तं सर्वतन्त्रेषु यादानीं तत्प्रकाशितम् नमः सर्वस्वरूपेण नमः कल्याणदायके महासम्पत्प्रदा देवी धनदाये नमोऽस्तु ते महाभोगप्रदा देवी महाकामप्रपूरिते महामोक्षप्रदाय देवी धनदाये नमोऽस्तु ते ब्रह्मरूपे सदानन्दे सदानन्दस्वरूपिणी द्रुतसिद्धिप्रदे देवी धनदाये नमोऽस्तु ते उज्जसूर्यप्रकाशाभे उज्जत् आदित्यमण्डले शिवतत्त्वप्रदे देवी धनदाये नमोऽस्तु ते विश्वरूपे विश्वमते विश्वपालनकारिणी महासत्त्वगुणाक्रान्ते धनदाये नमोऽस्तु ते शिवरूपे शिवानन्दे कारणानन्दविग्रहे विश्वसंहाररूपे च धनदाये नमोऽस्तु ते पञ्चतत्त्वस्वरूपे च पञ्चाचारसदारते साज्या अभीष्टदे देवी धनदाये नमोऽस्तु ते इदं स्तोत्रं मया प्रोक्तं साधकाभीष्टदायकम् यः पठेत् पाठयेत् वापि सुलभते सकलं फलम् त्रिसन्ध्यं यः पठेत् नित्यं स्तोत्रं एतत् समाहिताम् सा सिद्धिं लभते शीघ्रं नात्र कार्या विचारणाम् इदं रहस्यं परमस्तोत्रं परमदुर्लभम् गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती अप्रकाशज्जमिदं देवी गोपनीयं परात्परम् प्रपठेत् नात्र सन्देहो धनवान् जयते अचिरात् इति गुप्तसाधनतन्त्रोक्तधनदा स्तोत्रं सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः।